సరస్వతి మా సరస్వతి మా థ్యాంక్ యూ సార్ థ్యాంక్ యూ.
मायुः सुमङ्गलीर्यं मधुरिमा कुन्दयदर्शना सौभाग्यमस्मै धात्वं विपरीतु माम्। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः नः शृण्वन्नोतिभिः सेदसादनौ देवे सरस्वते वाजेभिर्वाजिनीवते श्रीरामवित्र्यवदो श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् सदाशिवसमारम्भा व्यासशङ्करमध्यमां मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ॐ यो वैतां ब्रह्मणा
श्रियान्ना श्रीरङ्गेऽर्तयेदेता एव देवता प्रीणाते अनन्तरायाय सर्वस्तोमोतिरात्रिमुत्तममहद्भवति सर्वस्याप्यै सर्वस्य दिक्कै सर्वमेव तेनाप्नोति सर्वं जयते शतं जीव शरदो वर्धमान इति निगमो भवति शतमिति शतं दीर्घमायुः मरुतयेन वर्धयन्ते शतमेनमेव शतात्मानं भवते शतमनन्तं भवति शतमैश्वर्यो भवते शतमिति शतं दीर्घमायुः पश्यति पुत्रौ पश्यति पौत्रम् यः प्रजया पशुभिर्मिथुनैर्जायते आयुषेण एवं वेद शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते ॐ इषेत्वार्जेत्वा वायवस्तो वायवस्तदेवोपः सविता प्राप्यतु श्रेष्ठतमाय कर्मणाप्यायत्वमग्निय देवभागमोर्जस्वते पयस्वते प्रजापते रणमेवायक्ष्मामावस्तेन वीशतमागसगुंसो रुद्रस्य हेतः परमो वृणक्व ध्रुवा अस्मिन् गोपतोऽस्यात भक्तेर्यजमानस्य पशून् पाहे निमेन पुरोहितं यज्ञस्यादेव पुष्पितम् होतारं रत्नधाताौ ॐ या जाता औषधयो देवेभ्यस्त्रयगुं पुरा अन्दानि बभ्रो नामहगुं शतं दामानि सप्तशा शतं वो अम्भधामानि सहस्रमुतमौला अभाषतः कृत्वो योऽयमिमं मे अगतं कृता पुष्पावतेः प्रशोभतेः परनीरफला उता अश्वा इव चित्वरेर्वेरुधः पारयिष्णवः जाता औषधयो देवेभ्यस्त्रयगुं पुरा अन्दानि बभ्रो नामहगुं शतं धामानि सप्तशा भावामिन्द्राग्ने आहुवत्य उभाराधसः सहमाधयत्यै उभाधाता रविशाकुं रयेना उभावादस्य सातये हुवेवाम् अश्वगुम्भे भूरिदा उत्तराभां विजामातुर्दवाग श्यालात् अधा सोमस्य प्रयते युवभ्यामिन्द्राग्ने स्तोमं जनयामि नव्यम् ॐ शतमानं भवति भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते यजमानस्य आयुरारोग्यैश्वर्याभिवृद्धिरस्तु तथास्तु ॐ श्रियां मर्थश्यमायुष्यमारोग्यमावेधात् शोभामानं महीयते धान्यं धनं वशं बहुपुत्रलाभगुं शतसंवत्सरं शतं दीर्घमायुः यजमानस्य सम्पूर्ण आयुरारोग्यैश्वर्याभिवृद्धिरस्तु अस्तु तथास्तु ललिता परमेश्वरी अनुग्रह प्रसाद सिद्धिरस्तु श्री अमृतघटेश्वर स्वामी देवता परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु अस्तु तथास्तु समानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते सहना भवतो सहना भुनक्तु सह वीर्यं करवावहे तेजस्विनावधेतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः जनो रोचमानः शोभनः शोभमानः कल्याणः ललिता पराभट्टारिका महात्रिपुर सुंदरी अनुग्रह प्रसादेन यजमानस्य आयुरारोग्यैश्वर्याभिवृद्धिरस्तु तथास्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु तथास्तु संपूर्ण आरोग्यदा फलसिद्धिरस्तु तथास्तु भवते अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपमायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान्
आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति
Respected Deputy Commissioners, Sai Rangarao sir, Shashidharan sir, Sambana sir, Assistant Commissioners, Punarao sir, and Madam Nalayani, Principal Shankar sir, Nani Prasad sir, Chandramouli sir, Israel sir, and Rajeshwari Madam. In their absence, I would like to thank them. And I thank all my sisters, brother-in-laws, and again this side, wife side, and all of you, and the parents who have attended, and making the day of mine. Really, it is a wonderful day. For this, I should thank my mama, Praladrao, who was instrumental in bringing me to this stage. Because the moment I was up to 1 to 10th class, an average student, studying in the village, running behind the buses and lorries, passing English was difficult, and we had a general mathematics. Suddenly they were about to perform some religious function in the temple at the Bommatnalli. They came in the month of March. They asked me, are you ready to come to Hyderabad? I said yes. They brought me here. Fortunately or unfortunately, I passed in second class. Only 2 students passed in that batch in 10th class. I was a topper and another girl was the second student. And it was 352 marks or so. I don't know what is MPC. Nobody has studied in the village, so at that time MPC or anything. They said, are you ready to take MPC? Means I said, yes, okay. Then after joining 6 months, I could not follow anything. Not any subject, except Telugu was my second language. It was a very tough task. I was not knowing how to pronounce theta or beta or gamma or anything. When I was about to recover, my father had a paralytic stroke. So, 11th class I suffered like that. But by the grace of the God, I could clear it. But great thing is that my sister, elder sister Nagamani and her husband Sridhar Murthy, they took over the responsibility of my father. So I could not feel that absence. And she has taken the care to get married, both my sisters.